ओम श्री परमात्मने नमः श्रीमद् भगवत गीता अथत्रयोदशो अध्यायः श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्र मिथ्यभिधीयते एतद्यो वेदितं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञै चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानै यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारी यत् स यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतै छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः हि महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकंश पञ्च चैन्द्रियगोचरः इच्छाद्वेष सुखं दुःखं सङ्घातश्चेतनाधृतिः एतत्क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदं भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्य मनहङ्कार एव च जन्ममृत्युजराव्याधि व्याधि दुःखदोषानुदर्शनम् पुत्रदारगृहादिषु नित्यै च समचित् तत्त्वमिष्ठानिष्ठापपुपपपपपत्तिषु मयि चानन्ययोगेन भक्तिरव्याभिचारिणि विविक्तदेशसेवित्वमरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्त मज्ञानै यत्त यदतोन्यथा नेयन्यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादन्तत् सर्वतो मुखं सर्वतः श्रुतिमल्लोके सर्व मावृत्य तिष्ठति, सर्वेन्द्रिय गुणाभासम, सर्वेन्द्रिय विवर्जितम्, असक्तम् सर्व भूतचैव, निर्गुणं गुण भोक्तुच्यो, बहिरन्तश्च भूतानाम्, अचराइचरमेवचो, सुक्ष्मत्वात् तदविद्नैयन्। दूरस्थ चांक तत् अविभक्त चा भूते भूतेषु विभक्त स्थित भूतभर्तूच् तज्ञे ग्रसिष्णु प्रभवष्णुच्योतिषा तज्योतिमस परमुच्य ज्ञाजे ज्ञानगम्यम हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानै ज्ञेयै चोक्तं समासतः मद्भक्तः एतद् विज्ञाय मद्भावा योपपद्यते प्रकृतिं पुरुषै चैव उभावपि विकारांश्च गुणाश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुप्रकृतिरुच्यते पुरुषस्सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणङ्गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो पुरुषः परः य एवं वेत्ति पुरुषं प्रकृति च गुणैः सर्वथा वर्तमानोऽपि भी जायते। न स भूयोऽभिजायते ध्यानेनात्ममि निपश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेव मजानन्तश्श्रुत्वान्येभ्यः उपासते तेऽपि चातितरन्त्येव मृत् त्युं श्रुतिपरायणाः यावतः सञ्जायते किञ्चित् सत्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तै यः पश्यति स पश्यति समं पश्यन्नि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति पराङ्गतिं प्रकृत्येव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावमेकस्थम् अनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान्निर्गुणात्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यादाकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यथा प्रकाशयत्येकः कृष्ण लोकमिमौ रविः क्षेत्रं क्षेत्रि तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेव मन्तरै ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति दुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्री कृष्णार्जुन अर्जुन संवादय क्षेत्र, क्षेत्र विभाग योगो नामत्रयो दशो अध्यायः श्री कृष्णार्पणवस्तु